नमस्कारः मित्राणि, एतत् किम् अस्ति? भवन्तः जानन्तु वा? अस्माकं क्षेत्रे एतत् प्राप्यते। अस्य नाम किम् अस्ति तत्तु अहं न जानामि। अहं क्षेत्रे अस्मिन् समये क्षेत्रे अस्मि। भवन्तः पश्यन्तु, एतत् अस्माकं क्षेत्रं वर्तते। अत्र किम् अस्ति? गावः खादन्ति एतत् घासं वर्तते, तृणं वर्तते, न घासं। तत्र अपि अस्ति। तत्र तु गहुँ इति नाम्ना प्रसिद्ध अन्नं वर्तते। अन्यत्र अपि सन्ति एतत्। भवन्तः जानन्तु वा? अस्य नाम जानन्तु चेत् वदतु, लिखन्तु। आम्, नमस्कारः।